साखिल विभूतिः पाङ्गलीना माङ्गल्यगातु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः श्रीवस्त्रपाणिहितानि गतागतानि मायादृशा मधुकरेव महोत्तरेण सामेष्यं दिशतु सागरसंभवायामीलिताक्षमधिकं यमुनां मुकुन्दम् आनन्दकन्दमनिमेषमनन्ततन्त्रम् आदेशयस्थिरकनीनिककृष्णनेत्रम् भूते भवे मम भुजङ्गशयाङ्गनायाः स्वाभन्तरे मधुप्रभावात् मालयभाति मधुमासी मन्मथेन मय्यापदेतु तदिमं सदविषयार्थम् हेतुरधिकं दुरविद्विषोऽपि विमलजालजलश्रुतानि समदर्शनानि जगताञ्जननि अशेषयोगाधिराजनिधि अमराभिमुक्ति समयराक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गी अवलोकय माम् अकिञ्चनानां प्रथमं पात्रम् अकृत्रिमं दयायाः सुरनीतिकाक्षमधिकं यमुनां मुकुन्दम् स्वानन्दकन्दमनिमेषमनन्ततन्त्रम् आदेशरक्षितकनीनिककृष्णनेत्रम् भूते भवे मम भुजङ्गशयाङ्गनायाः नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्ते कमलेशनाय नमोऽस्तु भूते भुवनप्रसुप्ते नमोऽस्तु देवादिरक्षिताय नमोऽस्तु मामेव गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम श्री महागणाधिपतये नमः। ओम श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरि ओम हिरण्यवर्णाम्भरणीं सुवर्णरजतस्रजां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं विन्दयङ्गामश्वं पुरुषाणः अश्वपूर्वां प्रथमस्यां हस्तिनादप्रबोधिनीं मुपह्वये श्रीर्मा देवी दुषता कांसोऽस्मितां हिरण्यप्राकारामार्द्राज्वलन्तीं तृप्तां तर्पयन्ते पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसाज्वलन्तीं त्र्यम्लोके देवदिष्टामुदारां तस्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां मामृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तववृक्षोऽथ बिल्वः फलानि तपसानुदन्तु मायान्तराय बाह्या लक्ष्मी उपैतुमान् देवसखः कीर्तिश्च मणिना सह राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे तृप्तिपाशामलान्येषामलक्ष्मीर्न जयाम्यहम् समृद्धिं च सर्वान् निर्नुद मे गृहात् गच्छद्वारान् दुराधरिषान् नित्यपुष्टान् करीषिणीः
ईश्वरी गो सर्वभूतानां गामिहो बह्वये श्रियं मनसः काममातो वाचः सत्यमधीमहि रूपमं तस्य वै श्रीतां यशः कर्तमेन प्रजा भूता मयि सम्भवकर्तमा प्रियं वासय मे कुले मातरं पद्ममालिनी आपस्रजन्तु सिद्धानि चिक्लीनमसमे गृहे देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणे पुष्टिं सुवर्णां हेममालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां यस्करणीं यस्तिं पिङ्गलां पद्ममालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषाणः यस्य प्रयतो भोक्त्वा जुहुयागाज्यमन्वहो यः पञ्चदशर्चं च श्रीरामः सततं जपे आनन्दः कर्तमश्चैव चिक्लीत इति विश्रुता ते त्रयः पुत्राः स्वयं श्रीरेवता पद्मानने पद्मऊरो पद्माक्षी पद्मसम्भवे भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्त्यश्वाजादिगोरथं प्रजानां भवसि माता आयुष्मन्तं करोतु माम् चन्द्राभां लक्ष्मीमेषानां सूर्याभां श्रेयमीश्वरी चन्द्रसूर्याग्नि सर्वाभां श्रीमहालक्ष्मीमुपास्महे धनवद्भिर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो नाशुभामणि भवन्तु कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा परिषन्तु देवि भावरिदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यव ब्रह्मद्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्मि लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्थापिता हेमकुम्भैः किं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी दासीभूत समस्तदेवमनितां लोकैकदीपां पुरा श्रीमन्मन्दगणाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरा त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रिया सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौ पाशमपेतिमुद्रां करैर्वहन्तीं कमलासनस्था कोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके त्र्यम्बके देवि नारायणि नमोऽस्तु ते महादेव्यै च विद्महे विष्णुपत्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः